श्रीमात्रे नमः नमस्ते सिद्धिसेनानी आर्ये मन्दारवासिनी कापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यम् महाकालि नमोऽस्तु ते चंडी चंडे नमस्तुभ्यं तारिणी वरवर्णिनि कात्यायनी महाभागे कराली विजये जये सिकिपिञ्चध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गकेटकधारिणि गोपेन्द्रन्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुक्रिये नित्यकौशिकी पीतवासिनि अट्टहासे कोकमुके नमोऽस्तु रनप्रिये उमे शाङ्कभरी श्वेते कृष्णे कैटभनाशनी हिरण्याक्षि विरूपाक्षि सुधूम्राक्षि नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्भाकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवति दुर्गे कान्तारवासिनि स्वाहाकारं स्वधा चैव सावित्री वेधमात च तथा वेदान्त उच्यते स्तुतासि त्वमहादेवी विशुद्धेनान्तरात्मना जये ए भवतु मे नित्यम त्वत्पसाधा द्रजना जीरे कांतार भय भक्तानाम चालयेशु च चा। नित्यम वससि पाताले युद्धे जयसि दानवान त्वम जम्भनी मोहिनी च माया ह्रीं ससैधव चैव सावित्री जननी तथा तुष्टिं पुष्टिरुतिर्धि चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारिणेम् శ్రీ అర్జునకృత్రీ దుర్గాష్త్రం సంపూర్ణం